पुरा हरिस्त्वां किल सात्विकेन प्रसादयामासमखेन देवी सुरेषु तं श्रेष्ठतमं चकर्थ स तेन सर्वत्र बभूव पूज्यः अधर्मवृद्धिश्च यदा त्रिलोके धर्मक्षयश्चापि तदा भवत्या धर्मं समुद्धर्तुमधर्ममृद्धं मार्ष्टुं च देव्येश नियुज्यते हि स ईढ्यते सर्वत एव सर्वैः पत्न्या च भूतैश्च समं गिरीशः इलावृते पूरुषसन्निधाने सङ्कर्षणाख्यं भजते मुरारिम्, तमेव भद्रश्रवसोहयास्यं भद्राश्ववर्षे मुनयहास्तुवन्ती प्रह्लाद उच्चैर्हरिवर्षवासी विश्वार्तिशान्त्यैर्ृहरिं च नौती श्रीकेतुमाळे खलुकामरूपम् तं रम्यके मत्स्यतनुं मनुश्च हिरण्मये कूर्मशरीरभाजं स्तुवन्ति नारायणमर्यमाच महावराहं कुरुषुत्तरेषु भूराघवं किं पुरुषे हनुमान् तं नारदो भारतवर्षवर्ती नरं च नारायणमाश्रयन्ते सत्कर्मभूमिर्भरतस्य राज्यं सन्त्यत्र वैकुण्ठकथैकसक्ताः तीर्थाणि पुण्या श्रमपर्वताश्च जन्मात्रदेवाः स्पृहयन्त्यजस्रम् प्रह्लादपौत्रः सुथलाधिवासः सुरक्षितश्चात्मनिवेदनेन वार्धक्यरोगक्लम भीतिमुक्तो नौती सहस्रशीर्षः शिरसा दधक्ष्मा हलिहरेस्तामसमूर्तिरार्यैः संस्तूयमाणः सह नागकन्यः पाताळमूले च सलिलमास्ते विचित्ररूपं जगतां हिताय सर्वे स्तुवन्त्यच्युतमिद्धभक्त्या एनं वरदानदक्षम् मातः कृपार्ध्रे वरदे नमस्ते